जातम्। श्री गुरुभ्यो नमः। शृंगगिरिस्थ श्री राजीव गांधी परिसरे न्यायामृताद्वैतसिद्धिग्रन्थयोः पञ्चमिथ्यात्वलक्षणविचारः इत्यस्मिन् विषये कार्यशाला प्रवर्तते इति जानन्त्येव भवन्तः। तत्र च गतदिने अद्वैतसिद्ध्यनुसारं प्रथममिथ्यात्वलक्षणविमर्शः समभवतु। अद्य यत् इदानीं द्वितीयसत्रम् आरप्स्यते तत्र द्वितीयमिथ्यात्वलक्षणविचारः भविष्यति। तत्र च सुदूरात् सम्प्राप्ताः आचार्याः महेश्वरनम्बूदरिवर्याः तानहं प्रार्थये मञ्चम् अलङ्कुर्वन्तु इति। एते च आचार्याः महेश्वरनम्बूदरिवर्याः मद्रपुरिस्थ संस्कृतमहाविद्यालये वेदान्तविभागे आचार्याः वर्तन्ते। वेदान्तलोके अत्यन्तं प्रसिद्धाः, बहुभिः पुरस्कारैः सभाजिताः एते वर्तन्ते। यत् भारतसर्वकारेण प्रदीयते बादरायणपुरस्कारः इति, तेन च सम्मानिताः। एवं जगद्गुरु श्री श्री भारतीतीर्थमहास्वामिनां नाम्नि यः पुरस्कारः प्रदत्तः भारतीतीर्थपुरस्कारः इति, तेन च एते सभाजिताः सन्ति। तादृशाः आचार्याः अद्य द्वितीयमिथ्यात्वलक्षणविचारमत्र उपस्थापयन्ति। अतः तेभ्यः अवसरेऽस्मिन् कार्यशालापक्षतः स्वागतं व्याहरामि। समन्वयकान् आचार्यान् गणेशेश्वरभट्टवर्यान् प्रार्थये तेभ्यः पुष्पगुच्छप्रदानेन स्वागतं कुर्वन्तु इति। समेभ्योऽपि अत्र उपस्थितवद्भ्यः स्वागतं व्याहरामि। इदानीम् आचार्याः सम्प्रार्थ्यन्ते अग्रिमविचारान् अत्र उपस्थापयन्तु इति। नमस्सभायै। मायाकल्पितमातृतामुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। श्रीगुरुभ्यो नमः। विदुषः प्रणिपत्य सभ्यान् सर्वान् अभिनन्द्य अद्वैतसिद्धौ द्वितीयं मिथ्यात्वलक्षणं निरूपयितुम् अभिलषामि। तत्र समयस्तु वर्तते इति चिन्तयामि। किञ्चित् पूर्वपीठिकाम् उक्त्वा आरम्भं कुर्मः इति भाति। मध्ये यदि किमपि प्रष्टुमिच्छन्ति मध्ये एव पृच्छन्तु, पश्चात् वयं विस्मरामः। यतः अस्माकं मध्ये प्रश्नकरणेन क्लेशो नास्ति, कोपो न भवति, अतः चिन्ता मास्तु। मध्ये यत्किमपि प्रष्टुं शक्यते तदा तदा विचारं कृत्वा गच्छामः। अद्वैतसिद्धौ पङ्क्तेः अर्थवर्णने तथा यथाश्रुतार्थवर्णने महान् क्लेशः नास्ति इति चिन्तयामि। सामान्य न्यायभाषया वर्तते। न्यायभाषा इत्युक्ते तथा प्रकृष्टा न्यायभाषा, कठिना न्यायभाषा नास्ति, सामान्य न्यायभाषया वर्तते। मुक्तावलीपर्यन्तं ये प्रायेण परिचितवन्तः, परिचयं प्राप्तवन्तः, तेषाम् इदं सामान्य
भाषायां रचितम् इत्येव भाति, तत्र क्लेशो नास्ति। परन्तु कश्चन गूढाभिप्रायस्तु सर्वत्र भवितुमर्हति। स च अभिप्रायः यदि अस्माभिः ब्रह्मानन्दीयादिव्याख्याकाराणां निरूपणानुसारेण यदि बुद्धौ धारयितुं शक्यते तर्हि किं चिन्तयामि, अग्रे अग्रे करिष्यमाणानां प्रश्नानां अस्माकं समाधानकरणे महान् क्लेशो न भवति इति चिन्तयामि। यतः वदन्ति किल, न्यायामृतं रचितं व्यासतीर्थैः, तत्खण्डनाय सिद्धिः रचिता, तदुपरि किञ्चित् व्याख्याद्वयं रचितं, तदुपरि ब्रह्मानन्दीयं रचितं, तदुपरि पुनः अन्यद् रचितम्, एवम् अनेका परम्परा, खण्डनमण्डनपरम्परा अग्रे अग्रे गता इति वदन्ति। वस्तुतो विचार्यमाणे तथा अग्रे अग्रे गन्तव्यं किमपि नास्ति, अत्रैव स्थगयितुं शक्यते इति अस्माकं कश्चन प्रत्ययः जायेत अवश्यं, यदि ब्रह्मानन्दीयानुसारेण अद्वैतसिद्धेः अर्थः मनसि गृह्यते। परन्तु इदानीं ब्रह्मानन्दीयग्रन्थं व्याख्यातुम् अस्माकं महान् समयो नास्ति। यद्यपि तत्र केचन अवान्तरविचाराः अनेके कृताः, तान् विचारान् न स्पृशामः, परन्तु सर्वत्र पङ्क्तेः तात्पर्यार्थः कश्चित् तैः निर्णीतः वर्तते। सः निर्णीतः अर्थः अस्माभिः गृह्यते चेत् सन्तोषः तावदेव। तावन्मात्रेणापि वयं तत्काले कृतार्थाः भवेम इति चिन्तयामि। पश्यामः, यथासम्भवं व्याख्यातुं यत्नं कुर्मः। इदानीं मम तु कार्यं किञ्चित् लघुभूतमस्ति, यतोहि प्रागेव द्वैताचार्याः न्यायामृतग्रन्थं व्याख्यातवन्तः युष्माकं पुरतः। तस्मात् तत्रत्याः एव पङ्क्तयः अत्रापि अस्मिन्नपि ग्रन्थे पूर्वपक्षभागे विद्यन्ते इत्यतः तासां पङ्क्तीनां व्याख्यानं कृतमेव तैः, कृतप्रायमिति न, कृतम् इत्येव वक्तव्यं, कृतमेव। पुनः एकवारम् अनुस्मरणं कर्तव्यं सिद्धान्तप्रस्तावाय, तावदेव मया कर्तव्यमस्ति। सिद्धान्तः कथं निरूप्यते इत्यत्र वयम् अधिकतया यत्नेन निरूपणं करिष्यामः इति चिन्त्यते। मया कल्पितमातृतामुखमृषाद्वैतप्रपञ्चाश्रयः इत्यादि मङ्गलश्लोके पश्यन्तु, प्रथमपादेन प्रथमपरिच्छेदस्य तात्पर्यं द्वैतमिथ्यात्वनिर्णयात्मकं प्रथमपरिच्छेदं ते सूचितवन्तः। द्वितीयपादेन अखण्डार्थनिरूपणम् आरभ्य निर्विकल्पकब्रह्मनिश्चयविषये विषयकं तात्पर्यकं द्वितीयपादार्थं ते सूचितवन्तः। एवमेव चतुर्थपादार्थं तृतीयपादार्थं तृतीयाध्यायार्थं तृतीयपादेन, चतुर्थाध्यायार्थं चतुर्थपादेन च सूचितवन्तः सन्ति। अनन्तरम् एतावत्पर्यन्तं कथम् आगतम्, एतावत्पर्यन्तं ग्रन्थः कथं गतः इति भवन्तः जानन्त्येव। अद्वैतसिद्धेः द्वैतमिथ्यात्वसिद्धिपूर्वकत्वात् द्वैतमिथ्यात्वमेव प्रथमतः उपपादनीयम् इति प्रतिज्ञां कृत्वा अयं ग्रन्थः आरब्धो वर्तते इति भवन्तः जानन्ति। अत्रापि पश्यन्तु, किञ्चित् उक्त्वा अग्रे गच्छामि। अहं प्रकृतविषयं प्रविशामि। अद्वैतसिद्धेः द्वैतमिथ्यात्वसिद्धिपूर्वकत्वात् इत्यस्ति। अस्याः अर्थविशेषः कश्चन ब्रह्मानन्दीये निरूपितः। कथं निरूपितः इति पश्यन्तु। इयं पङ्क्तिस्तु वस्तुगत्या अत्यन्तं सरला वर्तते। अत्र किं निरूपणीयमस्ति इति वयं सामान्यतः चिन्तयामः। अद्वैतसिद्धेः द्वैतमिथ्यात्वसिद्धिपूर्वकत्वं, संशयो नास्ति। अद्वैतसिद्धिः द्वैतमिथ्यात्वसिद्धिं विना न भवति। तस्मात् द्वैतमिथ्यात्वम् आदौ समर्थनीयम् इति अर्थः, तत्र कोऽपि क्लेशः नास्ति। परन्तु अत्र अर्थविशेषं ते आनीतवन्तः। किमर्थम् इत्युक्ते, सर्वत्र अपि यदा अत्यन्तं शास्त्रीयया पद्धत्या वयं प्रविशामः तदा किञ्चित् तत्र अर्थविशेषे प्रवेष्टव्यमेव वर्तते इति
अस्ति। यतोहि शास्त्रकाराः व्याख्याकाराः कथम् आलोचयन्ति इति पश्यन्तु। सर्वत्र तेषां पदार्थदृष्टिः, अत एव वयं पदार्थानां स्वरूपं विवेचयितुं तर्कसङ्ग्रहादिकं पठामः। पदार्थः इति अद्वैतसिद्धिर्नाम कः पदार्थः? द्वैतमिथ्यात्वसिद्धिर्नाम का? अद्वैतसिद्धेर्द्वैतमिथ्यात्वसिद्धिपूर्वकत्वात् इत्यस्ति किल। अद्वैतसिद्धिरेव द्वैतमिथ्यात्वसिद्धिः इत्यपि कस्यचित् शङ्का स्यात्। किम् अद्वैतसिद्धिर्नाम का अन्या वर्तते? द्वैतस्य मिथ्यात्वसिद्धिरेव अद्वैतसिद्धिः इत्यपि कस्यचित् प्रतीयते। अथवा अद्वैतसिद्धिः इत्युक्ते सा न कर्तव्या वर्तते, सा सम्पादनीया नास्ति, सा सम्पन्ना एव वर्तते। अद्वैतसिद्धिर्नाम आत्मनः स्वरूपम् इत्यपि। तर्हि द्वैतमिथ्यात्वमेव अस्माभिः समर्थनीयम्, अद्वैतसिद्ध्यर्थं पुनः यत्नान्तरं नावश्यकम् इत्यादि आलोचनं सम्भवति। एतत् व्याख्याकाराः कथं प्रविशन्ति इति पश्यन्तु। प्रथमतः द्वैतमिथ्यात्वसिद्धिर्नाम का इति पर्यालोचयामः। एतत् सर्वं किञ्चित् पर्यालोचनीयं, तदानीमेव अस्माकम् अग्रे ग्रन्थनिरूपणे स्वारस्यं लभ्यते। द्वैतमिथ्यात्वसिद्धिः इत्यस्य सिद्धिशब्दस्य निश्चयः इत्यर्थः। द्वैतमिथ्यात्वसिद्धिः इति प्रकृते अस्मिन् ग्रन्थे किं विवक्षितं स्यात्? द्वैतमिथ्यात्वविषयक अनुमितिः इत्येव। द्वैतमिथ्यात्वविषयक अनुमितिः परोक्षनिश्चयः एव, सन्देहो नास्ति। ज्ञातव्यं द्वैतमिथ्यात्वस्य समग्रस्य विश्वस्य मिथ्यात्वं प्रत्यक्षेण निश्चेतुं नैव शक्यते। मिथ्यात्वविषय समग्रजगद्विषयक मिथ्यात्वप्रत्यक्षम् इति नास्त्येव। ज्ञातव्यं जगन्मिथ्यात्वं परोक्षतया एव ज्ञातुं शक्यते, न तु प्रत्यक्षतः। तर्हि परोक्ष एव कश्चित् निर्णयः अपेक्षते, न तु प्रात्यक्षिकनिर्णयः। यतः किमर्थम् इत्युक्ते अस्माकं वयं ये संसारिणः स्मः, अस्माकं तु द्वैतमिथ्यात्वविषयक अपरोक्षज्ञानं नैव सम्भाव्यते। कस्य सम्भाव्येत? भवद्भिः वक्तव्यं कस्यचित् जीवन्मुक्तस्य सम्भाव्यते इति। जीवन्मुक्तः प्रपञ्चस्य मिथ्यात्वं पश्यति इति वक्तुं शक्यते वा? न शक्यते। यतः जीवन्मुक्तस्यापि अवस्थाद्वयं, समाध्यवस्था विक्षेपावस्था इति। समाध्यवस्थायां का स्थितिः? समाध्यवस्था नाम का भवति? निर्विकल्पकचिन्मात्रज्ञानावस्था भवति, सैव समाध्यवस्था इत्युच्यते वेदान्तरीत्या। निर्विकल्पकचिन्मात्रवृत्तिः अखण्डाकारज्ञानम् इति शब्देन अस्माभिः उच्यते। अखण्डाकारवृत्तिः, इयम् अखण्डाकारवृत्तिः एकैव वर्तते समाध्यवस्थायां, सा च वृत्तिः निर्विकल्पकवृत्तिः। तर्हि ब्रह्मसत्यं जगन्मिथ्या इत्येतत् सर्वं साकारं ज्ञानं सप्रकारकं ज्ञानं तत्र वर्णयितुं न शक्यते। एवञ्च समाध्यवस्थायां चिन्मात्रं विषयः इति कृत्वा द्वैतमिथ्यात्वविषयकं प्रत्यक्षं तत् न भवति। यद्यपि तत् प्रत्यक्षज्ञानं, परन्तु चिन्मात्रविषये प्रत्यक्षज्ञानं, न तु द्वैतमिथ्यात्वादिविषये। द्वैतं न भासते एव। अस्तु, तर्हि विक्षेपावस्था स्वीक्रियतां। सः समाधेः उत्थितः यदा प्रपञ्चं पश्यति तदा द्वैतमिथ्यात्वनिश्चयः भवति वा? निश्चयः भवति, परन्तु न प्रात्यक्षिकः। किमर्थम् इत्युक्ते तस्य इन्द्रियसन्निकर्षादिना विषयज्ञानं वर्तते। तर्हि इन्द्रियसन्निकर्षजन्य तद्वत्ता बुद्धिः उच्यते खलु। अत्र घटो वर्तते इति इन्द्रियसन्निकर्षेण यदा घटवत्ता बुद्धिर्जायते तदानीं स एव घटः तत्रैव अभावप्रतियोगित्वेन ज्ञातुं शक्यते, प्रत्यक्षेण ज्ञातुं न शक्यते। अयं क्लेशः। ज्ञातुं न शक्यते इति न वदामि, परोक्षनिश्चयस्तु तदानीमपि अप्रामाण्यज्ञान अनास्कन्दितः तिष्ठति।
तत्र सन्देहो नास्ति, परन्तु प्रात्यक्षिकं ज्ञानम् इत्येतत् तस्मिन् समये प्रतिबध्यते। अभिप्रायभेदः अस्ति चेत् उच्यताम्। प्रात्यक्षिकमेव न प्रतिबध्यते किल, प्रायः प्रतिबध्यकोटौ यदा प्रतिबन्धकभावं कथयामः तदानीं लौकिकसन्निकर्ष अजन्या बुद्धिः प्रतिबद्ध्या इत्युच्यते। प्रतिबध्यकोटौ स्थाप्यते, प्रतिबन्धककोटौ न स्थाप्यते। तथापि लौकिकसन्निकर्षेण तद्वत्ता बुद्धिरस्ति चेत् तत्र लौकिकसन्निकर्षेण तदभावत्ता विषयकप्रत्यक्षं न भवति इति तु अङ्गीकर्तव्यमेव। अनुभवस्तथा वर्तते। इदानीं लौकिकसन्निकर्षः इत्यादिकं त्यजामः। वेदान्तरीत्या प्रत्यक्षसामग्री काचन वर्तते, तया सामग्र्या अपि अपरोक्षज्ञानं न भवति। अस्माकं किम् अपेक्षते? द्वैतमिथ्यात्वविषयकं प्रत्यक्षम् अपेक्षते। तन्निरूपयितुं यत्नं कुर्वन्नस्मि। द्वैतमिथ्यात्वविषयकं प्रत्यक्षं नाम कीदृशं भवति? द्वैतम् अत्यन्ताभावप्रतियोगी इति प्रत्यक्षम् अपेक्षते। इदं वक्तव्यं किल, यदि प्रतिबन्धकनिश्चयः अस्ति तदानीं प्रतिबध्यत्वेन यज्ञानं प्रसिद्धं तत् प्रत्यक्षं भवितुमर्हति, अन्यादृशं भवितुं नार्हति इत्येतावत् स्वीकरणीयमेव भवति। प्रायः अन्वयव्यतिरेकाभ्याम् इदं तथैव निश्चितं। तद्वत् इदानीं यदि अत्र घटो अस्ति इति जानाति, घटस्य सत्त्वं निश्चिनोति इन्द्रियसन्निकर्षादिना, तावता घटो नास्ति इति परोक्षबुद्धिः न स्यात्, प्रत्यक्षं तु भवितुमर्हति। इदानीं परोक्षनिश्चये अस्माकं किमस्ति स्थितिः? परोक्षनिश्चयस्य तु प्रतिबन्धो नास्ति। यतः यद्यपि इन्द्रियसन्निकर्षेण घटसत्ताबुद्धिर्जायते, परन्तु अत्र प्रामाण्यनिश्चयः बाधितः। अप्रामाण्यज्ञान आस्कन्दिता एव इयं बुद्धिरस्ति इति तु परोक्षनिश्चयस्य प्रतिबन्धकं नास्ति, परन्तु प्रत्यक्षनिश्चयो न भवति। बाधितानुवृत्तिरेव। बाधितानुवृत्तिः इत्यस्य अर्थः कः इत्युक्ते तत्र सत्त्वग्राहि प्रत्यक्षे प्रामाण्यनिश्चयो बाधितः। प्रत्यक्षं तु जायते जीवन्मुक्तस्य, परन्तु तत्र प्रामाण्यनिश्चयो नास्ति, अप्रामाण्यनिश्चयो वर्तते इति स्थितौ परोक्षनिश्चयस्य प्रतिबन्धो नास्ति। परोक्षनिश्चये एव अपेक्षते, तावदेव अपेक्षते च। इदम् अवगन्तव्यम्। अस्माकं तत्र मुमुक्षूणामपि द्वैतमिथ्यात्वप्रत्यक्षं नापेक्षते। द्वैतमिथ्यात्वविषयकपरोक्षज्ञानम् अनुमित्यात्मकं वा शाब्दबोधात्मकं वा पर्याप्तमस्ति। तत्र अप्रामाण्यज्ञान आस्कन्दितं न भवेत् इत्येव। अप्रामाण्यज्ञान आस्कन्दितं वर्तते चेत् उपयोगो नास्ति। तस्मात् अप्रामाण्यज्ञान अनास्कन्दितपरोक्षमिथ्यात्वनिश्चयेनैव किं भवति? सत्यत्वनिश्चयः शिथिलीक्रियते नाम सत्यत्वनिश्चये प्रामाण्यबुद्धिः त्यक्ष्यते। तावता अस्माकं कार्यं सिद्ध्यति इत्येव। चित्तशान्तिर्भवति। अनुपलब्धिप्रमाणेन इति आचार्याः पृच्छन्ति। अनुपलब्धिप्रमाणेनापि किं भवति? शुक्तौ इदं रजतम् इति भ्रमानन्तरं नात्र रजतम् इति अनुपलब्ध्या जायमानं ज्ञानं यद्यत्र रजतं कालत्रये स्यात् इदानीमपि उपलभ्येत, न इदानीम् उपलभ्यते, न वा पूर्वम् उपलब्धम् इति शुक्तौ रजतमिथ्यात्वम् अनुपलब्धिप्रमाणेन प्रत्यक्षमेव ग्रहीतुं शक्यते, सन्देहो नास्ति। यतः अत्र एकस्य रजतस्य विषये तत् पुरवर्तिरजतस्य अभावः तत्रैव प्रत्यक्षीकर्तुं शक्यते इति वयम् अङ्गीकुर्मः। न शक्यते इति न। जगन्मात्रविषयकमिथ्यात्वनिश्चयविषये अयं क्लेशः। तावदेव। नमस्कारः। समग्रस्य जगतः मिथ्यात्वं प्रत्यक्षीकर्तुं न शक्यते इत्येव अभिमतमस्ति। यत्र ब्रह्मणि जगत् स्यात् तर्हि उपलभ्येत, यस्मान् नोपलभ्यते तस्मान् नास्ति इति जगदभावविषयकः प्रत्यक्ष अनुभवः जायेत। समीचीनम्। एतदेव मया इदानीम् आक्षिप्तं। यद्यत्र जगत् स्यात् ब्रह्मणि तर्हि उपलभ्येत न तु उपलभ्यते। इदं कदा वक्तव्यं? समाध्यवस्थायां वक्तव्यं। समाध्यवस्थायाम् एतादृश अनुसन्धानस्य प्रसक्तिरेव नास्ति। विक्षेपावस्थायां तु उपलभ्यते एव जगत्। तस्मात् तदानीमपि अयं तर्कस्तु नावतारयितुं शक्यते।
तस्मात् अनुपलब्धेः प्रसरो नास्ति इत्येव। समग्रजगद्विषये शुक्तिरूप्यविषये शक्यते इति एकः निर्णयः। एवञ्च प्रकृतम् अनुसरामः। तथा च मिथ्यात्वसिद्धिर्नाम मिथ्यात्वविषयकपरोक्षनिश्चय एव अस्माभिः एष्टव्यः वर्तते। प्रत्यक्षनिश्चयाय प्रत्याशा न कर्तव्या। एतावता जगन्मिथ्यात्वं मम न प्रत्यक्षीकृतम् इति तु काचित् न्यूनता नास्ति, सा कदापि न भवति। परोक्षनिश्चयः दृढीक्रियताम् इत्येव शास्त्रस्य उपदेशः। एतादृशपरोक्षनिश्चयः इदानीं द्वैतमिथ्यात्वसिद्धिः। इयं सिद्धिस्तु अद्वैतसिद्धेः प्राग् आवश्यकी इति ग्रन्थकारेण स्पष्टं निरूप्यते। किमर्थम् आवश्यकी इति पृष्टे किं तयोः कार्यकारणभावो वर्तते वा इत्यादि चिन्ता प्रसरति। तत्र एका जिज्ञासा तु इदानीं शान्ता वर्तते। किमित्युक्ते एतावता व्याख्यानेनैव अद्वैतसिद्धिः द्वैतमिथ्यात्वसिद्धिः इत्येतत् पदार्थद्वयमेव न तु एकम्। अद्वैतसिद्धिरेव द्वैतमिथ्यात्वसिद्धिः इति न। अद्वैतसिद्धिरन्या। का नाम अद्वैतसिद्धिः इति पृष्टे आचार्यैः आरम्भे एव उक्तं द्वैताभावोपलक्षित ब्रह्म निर्विकल्पकनिश्चयः अद्वैतसिद्धिः इत्युक्तवन्तः आचार्याः। इदम् अपरोक्षं, सन्देहो नास्ति। द्वैताभावोपलक्षित निर्विकल्पक ब्रह्मनिश्चयः। तर्हि इदमेव अस्माभिः अखण्डाकारवृत्तिः इति शब्देन शास्त्रे व्यवह्रियते। एवञ्च पश्यन्तु, अद्वैतसिद्धिः स्वाभाविकी वर्तते। तस्मात् अद्वैतसिद्ध्यर्थं नैव यतनीयम्, अस्माभिः द्वैतमिथ्यात्वसिद्ध्यर्थमेव यतनीयम् इत्यभिप्रायेण इयं पङ्क्तिः प्रवर्तते इति व्याख्यातुं शक्यते वा? न शक्यते। किमर्थम् इत्युक्ते अद्वैतसिद्धिः न स्वाभाविकी। अद्वैतं स्वाभाविकं भवतु, अद्वैतसिद्धिः न स्वाभाविकी। अद्वैतम् इत्युक्ते द्वितीयाभावोपलक्षितं ब्रह्म। द्वितीयाभावोपलक्षितं ब्रह्म अद्वैतम्, अद्वैतपदार्थः। न विद्यते द्वैतं यस्मिन् तदिति व्युत्पत्त्या द्वितीयाभावोपलक्षितं ब्रह्म अद्वैतपदार्थः। अयं तु स्वाभाविको भवति। तत्रापि द्वितीयाभावस्य सिद्धिः अपेक्षते। तदंशे किञ्चित् नाम प्रयत्नसाध्यत्वमस्ति। अत्रापि पश्यन्तु, अद्वैतसिद्धिशब्दः वर्तते। सिद्धिशब्दस्य योजनेन अधिकार्थः वक्तव्यः। सिद्धिर्नाम निर्णयः। निर्णयो नाम यत्किञ्चित् निर्णयो नाम नास्ति, किन्तु पूर्वोक्तरीत्या निर्विकल्पक निश्चयः, तत्रापि अप्रामाण्यज्ञान अनास्कन्दितनिश्चयः इति वक्तव्यम्। तर्हि स तु न स्वाभाविकः, किन्तु प्रमाणेन जन्यं किञ्चित् ज्ञानं, जन्यः ज्ञानविशेषो वर्तते। तस्मात् अद्वैतसिद्ध्यर्थं यत्नः कर्तव्य एव। यत्नः न कर्तव्यः इति न, यत्नः कर्तव्यः। यत्नेन आर्जनीयं तत् ज्ञानम्। अद्वैतसिद्धिरार्जनीया वर्तते। अपि च यदि अद्वैतसिद्धिः स्वाभाविकी स्यात्, ब्रह्मरूपैव इत्यभिप्रायेण यदि व्याख्यानं क्रियते, कर्तुं शक्यते। परन्तु ग्रन्थपङ्क्तेः योजने क्लेशो भवति। ग्रन्थकारः किं लिखति? अद्वैतसिद्धेः द्वैतमिथ्यात्वसिद्धिपूर्वकत्वं लिखति। तर्हि ततः पूर्वं किञ्चिदस्ति इति प्रतिपादनेन इदं पाश्चात्यम् इति ज्ञायते। पश्चात् उत्पत्स्यमानं किञ्चित् अद्वैतसिद्धिपदार्थः इति ज्ञायते। एतत् सर्वं पश्यामश्चेत् अत्र पौर्वापर्येण विद्यमाननिश्चयद्वयं विवक्षितम् इति स्पष्टं जातम्। अद्वैतसिद्धिर्नाम द्वैताभाव उपलक्षित निर्विकल्पक ब्रह्मनिश्चयः, ब्रह्मविषयक निर्विकल्पकनिश्चयः अद्वैतसिद्धिः। अयमेकः निश्चयः। ततः प्रागपेक्षिता इयं द्वैतमिथ्यात्वसिद्धिर्नाम पूर्वोक्तरीत्या अत्र अनुमानं प्रवर्तते इति कृत्वा अनुमानेन जायमाना अनुमितिः अत्र विवक्षिता। तथा च द्वैतमिथ्यात्वविषयक अनुमितिः द्वैतमिथ्यात्वसिद्धिः। अस्तु, एतावत् जातम्। इदानीम् अनयोः अत्र पौर्वापर्यभावः केन अभिप्रायेण उच्यते इति चिन्ता। नियमेन पूर्वमपेक्षते इत्युक्ते नियमेन पूर्वमपेक्षते नाम कारणम् इति सिद्ध्यति। तर्हि अद्वैतसिद्धिं प्रति द्वैतमिथ्यात्वसिद्धिः कारणम्
इति कार्यकारणभावो वक्तुं शक्यते वा इति अग्रे परीक्षा। यदा इयं परीक्षा क्रियते तदा न शक्यते, नैव शक्यते इति निर्णयो भवति। किमर्थं? सिद्धिर्नाम ज्ञानविशेषः खलु। यदा ज्ञानयोः द्वयोः कार्यकारणभावश्चिन्त्यते तदा केन रूपेण अनयोः कार्यकारणभावः इत्यादि चिन्ता भवति। किं कृत्वा किं कार्यतावच्छेदकं किं कारणतावच्छेदकम् इत्युक्ते विशिष्टबुद्धित्वेन रूपेण विशेषणज्ञानं एवं रीत्या चिन्ता भवति। नैयायिकानां स्वभावतः तेषां मनः तथा गच्छति। किम् इयं विशिष्टबुद्धिर्वा? किमर्थम् अपेक्ष्यते? द्वैतमिथ्यात्वनिश्चयः किमर्थम् अपेक्ष्यते इति चिन्ता भवति। तदानीम् एते वर्णयन्ति तत्र एवमस्ति क्रमः। अस्माभिः समर्थनीयं तु वस्तुगत्या किं भवति? द्वैतमिथ्यात्वनिश्चयः इत्युक्ते सः न कारणम् अपि तु विचार्यमाणे अन्यथा सिद्धमेव इति आगमिष्यति। अन्यथा सिद्धमिति कृत्वा भवद्भिः उपेक्षितुं न शक्यते। इदं नियत अन्यथा सिद्धं। नियत अन्यथा सिद्धानि कानिचित् भवन्ति खलु, दण्डत्वादिकमादिमं नियत अन्यथा सिद्धं भवति। तस्मात् अवश्यं यत्र अद्वैतसिद्धिर्भवति इत्युक्ते द्वैताभावोपलक्षितनिर्विकल्पकनिश्चयः यत्र यत्र जायते तत्र ततः पूर्वम् अवश्यम् अद्वैतसिद्धिरस्ति एव। गगनवत् इति मास्तु, किञ्चित् तत्र प्रयोज्यप्रयोजकभावः अस्ति। कथम् इति निरूप्यते। एतत् सरलतया निरूप्य अहम् अग्रे गच्छामि। न आयाति, अन्यथा सिद्ध भिन्नत्वमपि अपेक्षते। अत एव मया उक्तम्। अन्यथा सिद्ध भिन्नत्वम् अस्य अन्यथा नियत अन्यथा सिद्धत्वं चेत् तर्हि तद् भिन्नत्वं किं तद् भिन्नं किञ्चित् कारणमस्ति अस्ति एव न तथा न। यद्यपि इदम् अन्यथा सिद्धं भवति तथापि अवश्यम् अपेक्षते इत्येव। अवश्यम् अपेक्षते। कारणत्वेन व्यवहारे कर्तव्ये तत्र किञ्चित् साङ्केतिकक्लेशः तावदेव। तत् कथम् इति निरूपयामि, तदा स्पष्टं भवति। इदानीम् एतेषां निरूपणक्रमः कः इति पश्यन्तु। अद्वैतसिद्धिर्नाम का? पूर्वोक्तरीत्या द्वैताभाव उपलक्षित ब्रह्मविषयक निर्विकल्पक निश्चयः। तत्र एकः कार्यकारणभावः उपलक्षितबुद्धिं प्रति विशिष्टबुद्धिः कारणं, तदुपलक्षितबुद्धिं प्रति तद्विशिष्टबुद्धिः कारणम् इति कश्चन कार्यकारणभावः लोके सिद्धः। यथा काकोपलक्षितदेवदत्तगृह बुद्धिं प्रति काकविशिष्टदेवदत्तगृह बुद्धिः कारणम्। अयं कश्चन कार्यकारणभावो वर्तते। एवं चेत् पश्यन्तु, एतत् कथं निरूपणीयं? काकोपलक्षितदेवदत्तगृह बुद्धिर्नाम का? वदन्तु। काकोपलक्षितदेवदत्तगृह बुद्धिर्नाम का? न पश्यन्तु, काकोपलक्षितं देवदत्तगृहम् इति बुद्धेराकारो न वक्तव्यः, देवदत्तगृहम् इत्येव। अतएव काकः उपलक्षणम् इत्युक्ते ज्ञाने विषयो न भवेत् एतदर्थमेव। ज्ञाने विषयो मा भवतु, ज्ञाने सः विषयो मा भवतु इत्येतदर्थमेव उपलक्षणम् इति शास्त्रे शब्दः प्रयुज्यते। अन्यथा विशिष्टम् इति किमर्थं नोच्यते? द्वैताभाव विशिष्ट ब्रह्मविषयक निश्चयः इत्युक्ते सः निर्विकल्पको न भवति। भानं स्वीक्रियते किल? न स्वीक्रियते। मया पश्यन्तु, तदन्यरूपलक्षणम् इदमन्यत्। तत्र तद्दण्डी नास्ति इत्यादि स्थलेषु, अथवा एवं तद्दण्डी नास्ति, महानसीयबन्धिर्नास्ति इत्यादि स्थलेषु तत्र यदि भानमस्ति तद् विशेषणमित्येव स्वीकर्तव्यमित्येव। उपलक्षणत्वं स्वीकृतं, किन्तु भानमपि स्वीकृतं। किं भवति? अहं तद् अग्रे गच्छति चेत् क्लेशः स्यात्, समयो गच्छेत्। परन्तु भवतां सूचयामि, नैयायिकैः उपलक्षणम् उपाधिः विशेषणम् एतत्त्रयं न चिन्तितम्। उपलक्षणं विशेषणम् एतद्द्वयमेव। इदानीम् उपाधिस्थाने इदं तैः उच्यमानमस्ति। उपाधिः इति वेदान्तशास्त्रे यत् विलक्षणं निरूप्यते, उपहितम् उपाधिः उपहितम् इति यदस्ति, तत्स्थानेपि नैयायिकाः उपलक्षणमिति शब्दं प्रयुञ्जते। तस्मात् भवता यत्र यत् स्थलम् उदाहृतं, परिचायकेन शब्देन कुत्रापि ग्रन्थे इदानीन्तनग्रन्थेषु व्यवहारः न दृश्यते, प्राचीनग्रन्थे स्यात्। भवद्भिः यत् स्थलम् उदाहर्तव्यं तत्र अस्माकं रीत्या सः उपाधिः
वर्णषष्ठ्यवच्छिन्नं नभः इत्यत्र अवच्छेदक उपाधिरेव। अनन्वयित्वं कुत्र अपेक्षते? उपाधिः इति व्यवहारः अस्ति एव नास्ति, परन्तु तत्रापि चिन्तनीयं किन्तु वैलक्षण्यम् अन्यादृशं तैः किञ्चित् वैलक्षण्यं वक्तव्यं। तत्रापि कदाचित् उपाधेरपि ज्ञाने अविषयत्वादिकम् अविषयत्वं वक्तव्यमस्ति। भवतु तत्र न प्रविशामि इदानीं, तत्र अन्यः विषयः स्यात्। इदानीं पश्यन्तु, उपलक्षितबुद्धिः इयम् इति वक्तव्यं। काकवत् देवदत्तगृहम् इति बुद्धिः विशिष्टबुद्धिः। काकवत् देवदत्तगृहम् इति बुद्धि अनन्तरं देवदत्तगृहं सः स्वरूपेण पश्यति किल, इयं बुद्धिः काकोपलक्षितदेवदत्तगृहबुद्धिः इति वक्तव्यम्। एवञ्च काकवत् देवदत्तगृहम् इति कश्चित् उपदिशति, तस्मात् वाक्यात् जायमानं प्रथमज्ञानं यदस्ति तत् विशिष्टबुद्धिरेव। काकवत् देवदत्तगृहम् इति विशिष्टबुद्धिः। ततः परं सः देवदत्तगृहं पश्यति, तस्मिन् समये काकवत् देवदत्तगृहम् इति न देवदत्तगृहम् इत्येव, परन्तु तद् देवदत्तगृहं कीदृशं भवति, काकोपलक्षितम् इति उच्यते। इयं स्थितिः। एवञ्च यस्य तु काकवत् देवदत्तगृहम् इति बुद्धिर्नोत्पन्ना, तस्य देवदत्तगृहम् अजानानस्य इदं देवदत्तगृहम् इत्यपि बुद्धिर्न जायते इत्येव। तद्वदेव अत्रापि तर्हि किं भवति, कार्यकारणभावः सिद्धः। उपलक्षितबुद्धिं प्रति विशिष्टबुद्धिः कारणम् इति। प्रकृतमागच्छामः। प्रकृते द्वैताभाव उपलक्षित बुद्धिः वर्तते, अद्वैतसिद्धिः। तत्प्रति कारणीभूता बुद्धिः का नाम भवति, द्वैताभाव विशिष्ट ब्रह्म निर्विकल्पक निश्चयः। तस्याः आकारः वक्तव्यः। निर्विकल्पक निश्चयस्य तु आकारो न वक्तव्यः, यतः निर्विकल्पकत्वादेव अभिलापयोग्यो नास्ति। तत् कारणीभूतायाः विशिष्टबुद्धेराकारकः भवति, द्वैताभाववत् ब्रह्म। इदमेव द्वैताभाववत् ब्रह्म इति ज्ञानं द्वैताभाव विशिष्ट बुद्धिः। इयं बुद्धिस्तु इदानीं निर्विकल्पकबुद्धिं प्रति कारणीभूता वर्तते इति जातं। तर्हि इयं बुद्धिरेव द्वैतमिथ्यात्वनिश्चयः इति वा? तर्हि कारणं जातं, कारणत्वम् आगतं। तत्कारणम् एवं वक्तुं न शक्यते। किमर्थम् इत्युक्ते, द्वैताभाववत् ब्रह्म इति बुद्धिः द्वैतमिथ्यात्वबुद्धिर्वा? द्वैताभाववत् ब्रह्म इति बुद्धिः ज्ञानं द्वैतमिथ्यात्वनिश्चयः इति वक्तुं शक्यते वा? अंशे तु अस्ति किल, न शक्यते। यतः एतत् सर्वं द्वितीयमिथ्यात्वलक्षणनिरूपणाय अपेक्षते। द्वितीयमिथ्यात्वलक्षणं नाम इदमेव, द्वैताभाववत् ब्रह्म। परन्तु द्वैताभाववत् ब्रह्म इति न द्वैतमिथ्यात्वनिश्चयः। द्वैतमिथ्यात्वनिश्चयो नाम ब्रह्मवृत्ति अभाव प्रतियोगी द्वैतम् इति निश्चयः। न समानम्, आकारः भिन्नः वर्तते, विषयः समानः। तुल्यमिति वेद्यमिति वदन्तु, परन्तु अस्माकम् इदमपेक्षते, द्वैतवति ब्रह्मणि द्वैतवत् ब्रह्मनिष्ठ अत्यन्ताभाव प्रतियोगी इति तदपि अपेक्षते। द्वैतवति ब्रह्मणि विद्यमानस्य अत्यन्ताभावस्य प्रतियोगी द्वैतम् इति। तर्हि द्वैतविशेष्यक अत्यन्ताभाव प्रतियोगित्वप्रकारकबुद्धिः द्वैतमिथ्यात्वं निश्चयः। भवतां किम् आगतमस्ति इत्युक्ते, इदानीं ब्रह्मविशेष्यक द्वैताभावप्रकारकबुद्धिः उत्पन्ना। ब्रह्मविशेष्यक द्वैताभावप्रकारकबुद्धिः द्वैतमिथ्यात्वबुद्धिर्न, किन्तु द्वैतविशेष्यक ब्रह्मवृत्ति अत्यन्ताभाव प्रतियोगित्वप्रकारकबुद्धिः, द्वैतं ब्रह्मवृत्ति अत्यन्ताभाव प्रतियोगी इत्याकारकबुद्धिः द्वैतमिथ्यात्वनिश्चयः इत्यनेन अस्माकम् अपेक्षते। तत्रापि द्वैतवति ब्रह्मणि इति अधिकं योजनीयम्। एतत् कथं लभ्यते इत्युक्ते, पूर्वोक्तं विशिष्टज्ञानं पश्यन्तु। तत्र निषेधबुद्धि सा निर्विकल्पकबुद्धिं प्रति कारणीभूतं यत् विशिष्टज्ञानं, तस्य आकारः आसीत् द्वैताभाववत् ब्रह्म इति। द्वैताभाववत् ब्रह्म इत्याकारकः अयं निश्चयः निषेधात्मकः। निषेधज्ञानस्य प्रसक्तिपूर्वकत्वात् इत्युक्ते, यत्र निषेधः श्रुत्या बोध्यते तत्र प्रसक्तिरपेक्षते। नाङ्गीक्रियते वा? द्वैतस्य प्रसक्तिः अपेक्षते। प्रसक्तिं विना निषेधो न सङ्गच्छति। इत्युक्ते ब्रह्मणि द्वैत निषेधः अत्र द्वैतनिषेधः अत्र विषयीक्रियते। तर्हि द्वैतस्य प्रसक्तिं विना निषेधः कर्तुं न शक्यते। निषेधः यत्र क्रियते नाम नूतनतया बोध्यते,
एतत् किमर्थं वक्तव्यं वायौ रूपं नास्ति इति निषेधः क्रियते भोः वायौ रूपं कुत्र प्रसक्तम् इति कश्चित् पृच्छेत् तत्र वक्तव्यं किं भोः वायोः लक्षणं वक्तुं वायौ वस्तुगत्या विद्यमानः रूपाभावः मया अनूद्यते तदानीं चिन्ता नास्ति वायौ वस्तुगत्या विद्यमानः रूपाभावः भवता पूर्वमेव निर्णीतः सः मया अनूद्यते लक्षणनिरूपणाय न तु वायौ रूपं नास्ति इति भवता अज्ञातार्थः इदानीं बोध्यते इति न वायौ रूपं नास्ति इति अज्ञातार्थबोधकं वाक्यं चेत् वायौ रूपं कुत्र प्रसक्तम् इति झटिति प्रश्नः भवत्येव परन्तु लोकसिद्धं रूपाभावम् अनूद्य असाधारणधर्मत्वं विधातुं रूपरहितस्पर्शवान् वायुः इति वाक्यं प्रवृत्तं न तु वायौ रूपाभावं विधातुं प्रसङ्गादयं प्रश्नः इदानीं निषेधः सर्वोऽपि प्राप्तिपूर्वकश्चेत् अप्राप्तबाधः इति यः बाधः मीमांसकैः निरूप्यते तत्र अस्य नियमस्य बाधः न भवति मीमांसकैः अप्राप्तबाधः इति यत्र उच्यते तत्रापि प्रतियोगिप्रसक्तिरस्त्येव भ्रान्तिप्रसक्तिमादाय निषेधः इति प्राचीनरीत्या खण्डदेवाचार्यैः इतोपि परिष्कृतं परन्तु प्राचीनरीत्या पश्यामः न्यायप्रकाशादिरीत्या किमुक्तं तत्रापि प्राप्तबाधस्थलेपि भ्रान्त्या प्रसक्तिरस्ति तत्र उदाहरणं प्रविशामि चेत् तत्र गच्छति मास्तु तत्र नाम किं भवति होमसामान्यम् आहवनीयाधिकरणकम् इति श्रुत्या बोधितं तद्वशात् अयमपि होमः अयं तस्मात् आहवनीयाधिकरणकः पदहोमोऽपि अयमपि होमः होमत्वादेव आहवनीयाधिकरणकः इति अस्माकम् अनिमित्यात्मिका काचन बुद्धिः भ्रान्त्यात्मिका उत्पन्ना तां बाधते पदे जुहोति इति शास्त्रम् एवं रीत्या निरूपयन्ति मीमांसकाः तस्मात् प्राप्तबाधस्थलेपि भ्रान्तिप्रसक्तिरस्त्येव तत्र तु अर्थवादत्वात् दोषो नास्ति अर्थवादस्थले नापेक्षते अत एव अर्थवादस्थले अनूद्य प्राशस्त्यं बोध्यते इदमपि तद्वदेव अनुवादवाक्यं वायुरूपं नास्ति इति तु अनुवादवाक्यं न तु विधिवाक्यम् अज्ञातार्थं ग्राहयति इति न नेहनानास्ति किञ्चन इति वाक्यं तु प्रकृतस्य द्वितीयमिथ्यात्वस्य मूलभूतं श्रुतिवाक्यं किं करोति अथवा एकमेव अद्वितीयम् इत्यादि वाक्यं ब्रह्मणि प्रसक्तस्य द्वैतस्य निषेधं करोति तस्मात् प्रसक्तिरपेक्षते एकमेव अद्वितीयम् इत्यत्रापि प्रसक्तिरपेक्षते प्रसक्तिं च कः सम्पादयति इत्युक्ते लोके अस्माकं मानान्तरेण प्रसक्तिः सम्पन्ना परन्तु श्रुत्या विशिष्य प्रसक्तिः सम्पाद्यते किमर्थम् इत्युक्ते ब्रह्मणि जगतः प्रसक्तिः अस्माकम् इन्द्रियादिना नास्ति जगत् प्रसक्तं तत् ब्रह्मणि प्रसक्तम् इति वक्तुं न शक्यते अतः श्रुतिः किं करोति प्रपञ्चस्य तु इन्द्रियादिना प्रपञ्चः अस्ति इति प्रसक्तं तावदेव ब्रह्मणि प्रसक्तिं सम्पाद्य ब्रह्मण्येव निषेधं कुर्वती श्रुतिः किं करोति आदौ प्रसक्तिं सम्पादयितुं सदैव सौम्येदम् अग्र आसीत् इत्येवम् इदं सर्वं सत्तादात्म्यापन्नम् आसीत् इत्येवं सत्तादात्म्यम् उपदिशति तेन प्रसक्तिर्लब्धा अनन्तरं नेहनानास्ति किञ्चन इति निषेधं करोति अत्रापि नेहनानास्ति किञ्चन इति न एकमेव अद्वितीयम् इति निषेधं करोति अत्रापि यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः तमेव मन्ये आत्मानं विद्वान् ब्रह्मामृतोऽमृतम् इत्यादिना तत्र पञ्चजनाः इत्यादिना किं विवक्षितम् इति तु उपनिषद्भाष्ये विचारः वर्तते समग्रं जगत् गृहीतमस्ति समग्रस्य जगतः इह आत्मनि प्रसक्तिं सम्पाद्य अनन्तरं नेहनानास्ति इत्येवं नानात्वं भेदं निषेधति अतः अस्माकम् अपेक्षितांशः लभ्यते इति वयं वर्णयामः तर्हि किं जातम् अद्वैतसिद्धेः प्राग् अवश्यम् अपेक्षिता या द्वैताभावविशिष्टबुद्धिः द्वैताभाव उपलक्षितबुद्धेः प्राग् अपेक्षिता या द्वैताभावविशिष्टबुद्धिः तस्याः बुद्धेः निषेधबुद्धित्वात् प्राक् प्रसक्तिरपेक्षते तस्मात् प्राक् प्रसक्तिरपि श्रुत्यैव सम्पाद्यते एवञ्च श्रुत्या किं जातमिदानीं प्राक् प्रसक्तस्य जगतः अत्यन्ताभावविशिष्टं ब्रह्म उपस्थाप्यते प्राक् प्रसक्त जगदभावविशिष्टं ब्रह्म उपस्थाप्यते श्रुत्यैव प्राक् ब्रह्मणि जगतः प्रसक्तिं सम्पाद्य श्रुतिरेव स्वयं यदा ब्रह्म प्रपञ्चाभाववत् इति बोधयति इह नाना नास्ति इति बोधयति तस्मात् वाक्यात् साक्षात् किं लभ्यते इत्युक्ते द्वैतवत् ब्रह्म द्वैतात्यन्ताभाववत्
एवम् उच्यमाने आहार्यबुद्धिर्भवति इत्यादि परिहारः अन्यत्र वर्तते। तत्र अहं न प्रविशामि। किञ्चित् रूपभेदं कृत्वा आहार्यत्वं वारयितुं शक्यते इति ब्रह्मानन्दे उक्तं। तथा च किं जातम् इत्युक्ते द्वैतवत् ब्रह्म तदभाववत् इति यदा बुद्धिरुत्पन्ना, इयं द्वैतमिथ्यात्वनिश्च बुद्धिः इति न, परन्तु अस्यां बुद्धौ द्वैतमिथ्यात्वनिश्चयः तुल्यवित्तिवेद्यतया अनया बुद्ध्या लभ्यते। एवञ्च यः मनुष्यः द्वैतवति ब्रह्मणि द्वैताभाववत्वं जानाति सः अवश्यं तादृश अत्यन्ताभावप्रतियोगित्वं द्वैते जानाति, तुल्यवित्तिवेद्यतया जानाति इति कृत्वा द्वैते विद्यमानं यत् द्वैतवन्निष्ठ एवं द्वैतनिष्ठप्रकारतानिरूपितविशेष्यतावन्निष्ठ अत्यन्ताभावप्रतियोगित्वं द्वैते कश्चित् ज्ञातुं प्रभवति। तस्मात् एवं यत्र कुत्रापि अद्वैतनिश्चयः जायते श्रुतिवाक्यात् तत्र सर्वत्र एवं रूपेण विचार्यमाणे विशिष्टबुद्धिरपेक्षते। पूर्वं विशिष्टबुद्धिं यः सम्पादयति तस्य तुल्यवित्तिवेद्यतया अवर्जनीयतया द्वैतविषयकमिथ्यात्वनिर्णयोऽपि अवश्यं भवत्येव इति तु एका वस्तुस्थितिः प्रतिपाद्यते। एतावदेव। एतदर्थं एवञ्च कार्यकारणभावः साक्षात् वर्तते इति न, तथा निरूपयितुम् अस्माकं शास्त्रीय निरूपणपद्धतिम् अनुसृत्य निरूपयितुं कश्चित् क्लेशो वर्तते। सामान्य उपन्यासभाषया निरूपयितुं शक्यते, परन्तु एवं रीत्या यदा आनीयते तदा कश्चन क्लेशो वर्तते इत्यालोच्य एतादृश अर्थः ब्रह्मानन्द स्वामिभिः वर्णितः। आदितः उक्तस्य क्रमशः यदि सर्वासां बुद्धीनां सङ्ग्रहं कुर्मश्चेत् द्वैतबुद्धिः, द्वैतवत् ब्रह्मबुद्धिः, द्वैताभाववत् ब्रह्मबुद्धिः, द्वैताभावोपलक्षित ब्रह्मबुद्धिः। सत्यम्। अयं क्रमः जातः। अनन्तरं परन्तु अत्र किं भवति, आसां बुद्धीनां मध्ये नैकापि बुद्धिः द्वैतमिथ्यात्वबुद्धिः, परन्तु द्वैतमिथ्यात्वं तत्र अवर्जनीयतया विषयी भवति इत्तावदेव। यतः आकारवैलक्षण्यादेव, अन्यत् किमपि नास्ति। एवं रीत्या अत्र द्वैतमिथ्यात्व निश्चयस्य अवश्यं भावित्वम् उपपाद्य स च द्वैतमिथ्यात्वनिश्चयः कथं प्राप्तव्यः इत्युक्ते एवं वादजल्पवितण्डानाम् अन्यतमां कथाम् आश्रित्य सम्पादनीयम् इत्युक्त्वा अग्रे ग्रन्थः प्रवृत्तः वर्तते। अत्र साक्षात् इदानीम् अत्र प्रविशामि, यतः अस्य पीठिका जाता। एतत् मया केवलं पूर्वभागः वक्तव्यः इति कृत्वा उक्तम् इति न, इदम् अवश्यं बुद्धौ संस्थाप्य अग्रे गन्तव्यमस्ति। इदमेव स्वरूपम् इदानीं द्वितीयमिथ्यात्वलक्षणम् इति अस्माभिः निरूप्यते च। प्रायेण मया उपक्रमेणमेव उक्त्वा अयं भागः समाप्यते इति भाति। पङ्क्तिम् अग्रे पश्यामः। इतोपि किञ्चित् 10 निमेषपर्यन्तं वक्तव्यं वा? शक्यते वा? आम्, किञ्चित् अग्रे प्रविशामि। विप्रतिपत्तिवाक्यम् उक्तं, ब्रह्मप्रमातिरिक्त अबाध्यत्व इत्यादि विप्रतिपत्तिवाक्यं प्रदर्शितम्। अत्र ब्रह्मप्रमातिरिक्त अबाध्यत्वे सति अबाध्यत्वमिति तु शुक्तिरूप्यस्य बहिर्भावाय विशेषणं दत्तं। चिद्भिन्नत्वमिति शशशृङ्गस्य बहिर्भावाय, चिद्भिन्नत्वमिति ब्रह्मणः पक्षबहिर्भावाय, सत्त्वेन प्रतीत्यर्हत्वमिति शशशृङ्गादेर्बहिर्भावाय। अत्र इदम् अवधेयं। शशशृङ्गस्य बहिर्भावः किमर्थम् अपेक्षते इत्युक्ते शशशृङ्गमिति पदार्थः एव नास्ति इत्यपि शङ्का स्यात्, परन्तु तत् किमर्थं योजितं नाम वस्तुगत्या नापेक्षते। नैयायिकैः सह विप्रतिपत्तिश्चेत् तन्नापेक्षते इत्येव। किमर्थं नाम तत्र नैयायिकानां मते इति न, सामान्यशास्त्रप्रक्रियानुसारेण शशशृङ्गम् इति किञ्चित् अखण्डपदार्थः वक्तव्यः। नैयायिकाः तस्य व्याख्यानं कुर्वन्ति शशीयं शृङ्गमिति। तत्र शृङ्गे शशीयत्वम् आरोपितं, तद् न अत्र विवक्षितम्। अत्र शशशृङ्गम् इति अखण्डं किञ्चित् विवक्षितमस्ति। तत् शशशृङ्गमित्येव वक्तव्यं च नास्ति। यत्किमपि शब्दः उच्यतां परस्परं योजयितुं न शक्यते। घटपटः इत्युच्यताम्।
असदेव घटपटः इति अस्ति वा यत्किमपि असम्बद्धम् उच्यते चेत् तद् असदित्येव यत्र यन्नैव भवति तद्विशिष्टः सः उच्यते यत् सत्त्वेन प्रतीतियोग्यं नास्ति तस्य प्रतिनिधित्वेन अस्माभिः शशशृङ्गम् इति कस्यचित् एवम्। अभिषेकः कृतः तावदेव तदपि कस्यचित् प्रतीयते चेत् तत् प्रातिभासिकमेव प्रतीयमानं चेत् प्रातिभासिकं तत्र शङ्का मास्तु यत् प्रतीयते तत् प्रातिभासिकं न प्रतीयते इति अभिप्रायेण शशशृङ्गम् इति वदामः तावदेव शशशृङ्गमपि मम प्रतीयते इति कश्चित् विवदते वा प्रातिभासिकं तत् तस्य प्रतीयमानं शशशृङ्गं प्रातिभासिकं ब्रह्मण्यध्यस्तत्वादेव प्रतीयते इदानीं किं भवति न एकदा द्वाभ्यां सह विप्रतिपत्तिः इति वादसम्प्रदायः एकदा द्वाभ्यां सह विप्रतिपत्तिर्नास्ति माध्वेन सह माध्वं प्रतिपक्षीकृत्य विवदामश्चेत् माध्वस्य भाषया एव वक्तव्यं नैयायिकं प्रतिपक्षीकृत्य चेत् नैयायिकस्य अपेक्षितमेव विशेषणं दातव्यम् इति स्थितिरस्ति इदानीम् अयं ग्रन्थस्तु माध्वान् प्रतिपक्षीकृत्य कृतः वर्तते सर्वेपि ग्रन्थाः तथा न यथा इदानीं वेदान्तपरिभाषां पश्यन्तु वेदान्तपरिभाषायां सर्वोऽपि पूर्वपक्षः नैयायिकभाषया नैयायिकानां मतं मनसि निधाय वर्तते कश्चित् नैयायिकः पृच्छति तद्वदेव वर्तते वेदान्तपरिभाषायाम् अत्र तथा न अत्र माध्वः पृच्छति तेषां किं भवति अत्यन्ताभावः सर्वोऽपि अप्रामाणिकप्रतियोगिकः अत्यन्ताभावस्य प्रतियोगी असन् इति तेषां निर्णयो वर्तते अत्यन्ताभावस्य प्रतियोगी अप्रामाणिकः यः यः अप्रामाणिकः सः असन् असदपि प्रतीयते इत्यादि मतं स्वीकृत्य तेन स्थितमस्ति तस्मात् तं प्रति यदा क्रियते तर्हि असदपि असद्धर्मिकोऽपि व्यभिचारः बाधः एतत् सर्वं वक्तुं तस्य रीत्या शक्यते सः तदीयां रीतिम् अवलम्ब्य यदा पृच्छति तदा तदीयां रीतिम् अवलम्ब्य एव वयं निरूपणं कुर्मः तर्हि तं प्रति विवादः तं प्रति इदं विप्रतिपत्तिवाक्यम् इति कृत्वा तत्र इदं निवेशितमित्येव तत्र तु नो चेत् नापेक्षते घटादीनामपि असत्त्वं स्वीक्रियते वा एवम् अत्यन्ताभावप्रतियोगित्वं यत्र प्रामाणिकस्य घटाद्यभावः अत्यन्ताभावः इति नोच्येत तर्हि घटाद्यभावः अत्यन्ताभावः इति न तत्र संयोगाभावः इति इह भूतले घटो नास्ति इति तु घटसंयोगाभावः किञ्चित् वर्णयन्ति तत्र वायौ रूपं नास्ति इत्यादिकमेव वस्तुगत्या अत्यन्ताभावः वायौ रूपं नास्ति इत्यादिकमेव अत्यन्ताभावः कदापि प्रसक्तिर्नास्ति यस्य तस्यैव अत्यन्ताभावः इति वर्तते एतादृशी सः पक्षः अस्ति किन्तु तत्रापि इदानीं यः अत्यन्ताभावः सः अन्यत्र विद्यमानस्य रूपस्य इत्युच्यते वा नैयायिकरीत्या अथवा इति न निषेधस्थले नेदं रजतम् इत्यादि निषेधस्थले असत एव निषेधः इति अभिनव अन्यथा ख्यातिपक्षः असत एव निषेधः तस्मात् असतः निषेधप्रतियोगित्वम् अङ्गीकृत्य किल तन्मतं प्रवृत्तं तस्मात् तस्य आदरं कृत्वा वयम् एवं विप्रतिपत्तिवाक्यं रचयामः इत्येव नास्त्येव अतः तत्पक्षे असद्व्यावर्तकं किञ्चित् नापेक्षते इत्येव प्राचीनग्रन्थान् पश्यन्तु भवन्तः तत्र असद्व्यावर्तकम् इति किञ्चित् न स्थाप्यते न कर्तव्यम् इत्येव अस्ति उदयनाचार्यादिभिः तथैव निर्णीतम् आत्मतत्त्वविवेकादौ यत् क्षणिकं तत् यत् सत् तत् क्षणिकम् इत्यत्र व्यतिरेकव्याप्तिः उच्यताम् कुत्र इत्युक्ते असदन्तर्भावेण न वक्तव्यम् इति वदति असदन्तर्भावेण कोऽपि व्यवहारः असतः वादकथायां प्रवेशः एव नास्ति इत्येव सामान्य प्राचीनसम्प्रदायः एवं रीत्या असत्त्वमन्यत् मिथ्यात्वमन्यत् इति विवेचनं न कृतम् इदानीं किं जातम् असत् इति पदं पारिभाषिकं कृत्वा अस्माकं नव्यग्रन्थेषु प्रयुज्यते प्राचीन आकरग्रन्थेषु पुराणादिषु वा असत् इति मिथ्यापर्यायत्वेनैव सद्भिन्नम् अयमेव वाच्यार्थः सद्भिन्नं चेत् मिथ्या इत्येव सद्भिन्नं प्रतीयते तस्य खलु निषेधः कर्तव्यः अयं किं वदति माध्वः इत्युक्ते असदपि प्रतीयते इति वदति किल तस्मात् तेषां तत्परम्परायाम् आचार्याः तथा मन्यन्ते तस्मात् तथा स्वीकृत्य ग्रन्थः प्रवर्तते इत्येव प्राचीनरीत्या सद्भिन्नत्वम् इत्येव असद्व्यावर्तकं विशेषणं न तैः यदि एवं स्वीक्रियते तर्हि तस्य प्रतीयमानस्य असतः मिथ्यात्वं नेष्यते इति उक्तं स्यात् कस्य सिद्धान्तपक्षेपि इदानीम् असतः प्रतीतिः तेन अभ्युपगम्यते इति कृत्वा तत्पक्षम् अभ्युपगत्य इदानीं प्रवृत्तम् असत् इति किञ्चित् धर्मिवत् अभ्युपगत्य वस्तुगत्या धर्मी न असति अभिचारः इति वदामः खलु असति तद् व्यावृत्तिः क्रियते किल तेन एवम् असतः मिथ्यात्वं नास्ति तद् व्यावर्तनीयं पक्षे तस्य समावेशो न मा भूत् भवद्भिः इदं प्रष्टुं शक्यते
यदि असद्व्यावर्तकं विशेषणं न स्यात् तर्हि नैयायिकादिरीत्यापि अर्थान्तरं मिथ्यात्वसाधक अनुमानम् असत्त्वमादाय पर्यवस्यति। मिथ्यात्वसाधकम् अनुमानम् असत्त्वमादाय पर्यवस्यति इति अर्थान्तरं भवति वा? जगतः असत्त्वमादाय पर्यवस्यति इति अर्थान्तरशङ्का स्यात् तद्वारणाय पक्षविशेषणमिति वक्तुं शक्यते वा? न शक्यते। किमर्थम् इत्युक्ते अस्याः अर्थान्तरशङ्कायाः एव अवकाशो नास्ति। यतः असत्त्वमादाय पक्षे साध्यपर्यवसानमिति कथम्? असत्त्वं नाम अप्रतीयमानत्वं खलु। क्वचिदप्युपाधो सत्त्वेन प्रतीत्य अनर्हत्वम् असत्त्वमिति स्थिते किं प्रपञ्चस्य अप्रतीयमानत्वमेव अस्तु इति आपादयितुं शक्यते वा? प्रतीयते किल प्रपञ्चः, तस्मात् प्रतीयमानत्वादेव अप्रतीयमानत्वमेव अस्तु इत्यादाय अर्थान्तरचोद्यस्यैव अवकाशो नास्ति। सत्यं। यदा किञ्चित् प्रत्यक्ष मानविरुद्धं तदादाय अर्थान्तरशङ्का कर्तुं न शक्यते। तथा न। इदानीं तत्र प्रतीयते इत्युक्तं किल, प्रतीयते इत्युक्ते सत्त्वेन प्रतीयते इति न स्वीक्रियते इति वा तैः? सत्त्वेनैव प्रतीयते, सत्त्वेनैव प्रतीयते। असदपि सत्त्वेन प्रतीयते दोषवशात् तेषां मतं। तर्हि सत्त्वेन तदेव तैः तेषां मते मिथ्या इति शब्देन सत्त्वेन प्रतीयमानम् असदेव उच्यते इत्येव। अतएव असत्त्वं द्विविधम्। एवं किञ्चित् प्रतीयमानम् असत्त्वं, किञ्चित् अप्रतीयमानम् असत्त्वम्। एतत् किमर्थम् इत्युक्ते प्राचीनैः तथा असदिति शब्दः मिथ्यापरतया अपि प्रयुज्यते। इदानीं प्रतीयमानम् असत्त्वम् इति पदेन अन्ततो गत्वा मिथ्या इत्यत्रैव आगच्छति। पक्षः उभयसाधारणः अपेक्षते किल? अपेक्षते। अत्र इदानीं किं कृतं? तत्र असतः व्यावृत्त्यर्थं सत्त्वेन प्रतीत्यर्हत्वम् इति एकं विशेषणं दत्तं। सत्त्वेन प्रतीतिः तस्य भवति इति तेन स्वीक्रियते असतः। तर्हि सत्त्वेन प्रतीत्यर्हत्वम् आगतं, तर्हि असतः व्यावृत्तिः नैव भवति। तदर्थं तत्र परिष्कारः वर्तते। तदर्थं पुनः परिष्कारादिकमस्ति। वस्तुगत्या अस्माभिः एकं दिनं तदर्थमेव उपवेष्टव्यमस्ति। ब्रह्मप्रमा अतिरिक्त अबाध्यत्व इत्यादि विशेषणानां कृत्यं कीदृशम् इति यत्नेन विचारणीयमस्ति, उभयसाधारण्येन योजनीयम् इत्यादिकं वर्तते। सत्तादात्म्यम् इत्यादिकं योजनीयं। सत्तादात्म्यम् इति परिष्कर्तव्यं। सत्तादात्म्यं तेन नाङ्गीक्रियते। शुक्तिरूप्यस्य सत्त्वेन प्रतीयमानत्वं स्वीक्रियते चेदपि सत्तादात्म्यं न स्वीक्रियते इति तथा परिष्क्रियते। अन्येपि परिष्काराः तत्र भवन्ति। इदानीं वयं द्वितीयमिथ्यात्वलक्षणे प्रविशामश्चेत् प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वं वा मिथ्यात्वम् इति वाक्यं वर्तते। नेहनानास्ति इत्यादि श्रुत्यर्थे विवदमानं प्रति साध्यान्तरमाह प्रतिपन्नेति इति अवतारिका। तर्हि किं ज्ञायते अनेन? नेहनानास्ति किञ्चन इति श्रुत्या मिथ्यात्वं प्रतिपाद्यते। तया श्रुत्या यत् प्रतिपाद्यमानं मिथ्यात्वं तदेव इदम् इति रूपेण तत् श्रुतिमूलकम् इदं लक्षणम् आनीयते। किमर्थम् एतत् इदानीं वक्तव्यम् इत्युक्ते अनुमानं करिष्यामः, तत्र साध्यस्य स्वरूपं निर्वक्तव्यं, तत् स्वरूपम् इदमेव इति वर्ण्यते। अस्यापि उपयोगः कः इत्युक्ते नेहनानास्ति इत्यादि श्रुत्यर्थे विवदमानं प्रति इति। श्रुतेस्तात्पर्यं किम् इत्यत्र विवादः। सामान्यतः अनुमानमेव मास्तु, श्रुत्या उच्यते मिथ्यात्वं वयं स्वीकुर्मः इत्युक्ते तथा न। श्रुतेस्तात्पर्यं कुत्र इत्यत्र विवादो जातः। तर्हि तावन्मात्रेण न सिद्ध्यति इति कृत्वा अनुमानं प्रवर्तते इति पङ्क्तेरर्थः लभ्यते। परन्तु अत्र विचारणीयं, श्रुतेस्तात्पर्ये यदि विवादः अस्ति तर्हि तात्पर्य संशय निवारणाय तात्पर्यलिङ्गानि प्रदर्शनीयानि। मध्वसम्प्रदाये कथम् अभिप्रायः इत्युक्ते इह ब्रह्मणि, ब्रह्मणि इत्येव इह शब्दार्थः। नाना नास्ति इत्युक्ते तत्र ब्रह्मणः ये धर्माः तेषां परस्परभेदो नास्ति। ब्रह्मणः ये धर्माः अपृथक् सिद्धवत् भासमानाः, नैयायिकभाषया समवेताः इति चिन्तयामः। समवेता इति शब्दः न वक्तव्यः, तथापि बोधनाय ब्रह्मणि तादात्म्येन वा समवायेन वा ब्रह्मधर्माः इति ये प्रसिद्धाः तेषां परस्परभेदो नास्ति इत्यत्र श्रुतेरभिप्रायः इति तेषां तात्पर्यार्थः, तैः निर्णीतः अर्थः। अस्माकं तु निर्णीतः अर्थः ब्रह्मणः ये धर्माः इति विशिष्य कथने मानं नास्ति,
ब्रह्मणि यत्किञ्चित् प्रसक्तम् अत्र सङ्कोचकं किमपि नास्ति यत्किञ्चित् प्रसक्तं जगन्मात्रं प्रसक्तमस्ति तेषां सर्वेषामपि अत्र निषेधः तात्पर्यविषयीभूतो वर्तते तस्मात् नेह नानास्ति इत्युक्ते नाना अस्ति नाना किञ्चिदपि नास्ति इत्येव नाना किञ्चन इति वर्तते किञ्चन शब्दस्वारः स्यादपि नेह नानास्ति किञ्चन इति सर्वांशेन दृश्यस्य निषेधः इति श्रुत्यर्थे वयं तिष्ठामः इदानीं तात्पर्यसन्देहे सति तात्पर्यलिङ्गानि प्रदर्शनीयानि तस्मिन् स्थाने इदं किमर्थम् इदानीम् उपयुज्यते इत्युक्ते अत्र वक्तव्यं तात्पर्यलिङ्गमेव अत्र प्रदर्श्यते उपपत्तिरूपं तात्पर्यलिङ्गम् अत्र अस्माभिः वर्ण्यमानस्तु अर्थः कः इति प्रथमतः पुरस्कर्तव्यम् अयमेव अर्थः अस्माभिर्वर्ण्यते तत्र तात्पर्यलिङ्गानि वक्तव्यानि उपक्रमः उपसंहारः सर्वं वक्तव्यं तत्सर्वं सः श्रुत्वापि उपपत्तिर्नास्ति इति यदि सन्देहं प्रदर्शयेत् तर्हि उपपत्तिरस्ति का उपपत्तिः इत्युक्ते दृश्यत्वात् जडत्वात् इत्यादिकमेव उपपत्तिः हेतुरेव उपपत्तिः हेतुः उपपत्तिर्भवति वा इति विचारणीयं दृश्यत्वादेव दृश्यसामान्यस्य अत्यन्ताभावप्रतियोगित्वम् उपपन्नं वर्तते इति तं प्रति समाधानम् आगतम् इदानीं नेहनानास्ति इत्यादि श्रुत्यर्थे विवदमानं प्रति प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वं मिथ्यात्वम् इति यदा साध्यं वर्ण्यते तर्हि किं समाधानम् आगतं दृश्यत्वादेव ब्रह्मणि प्रपञ्चस्य त्रैकालिकनिषेधप्रतियोगित्वम् उपपन्नमस्ति इति उक्तं भवति कथम् उपपन्नं दृश्यं चेत् तत्र अस्ति इति खलु आयाति नास्ति इति आयाति वा किं भाति दृश्यते चेत् अस्ति जडं चेत् जडं भवतु तेन किं नास्ति इति कथं भवता साध्यते इत्युक्ते तत्र एतदुपरि महान् पराक्रमः कर्तव्यो वर्तते दृश्यत्वम् इति हेतोः निर्देशमात्रेण अस्माभिः विषयः अवगन्तुं न शक्यते अग्रे गत्वा दृग्दृश्यसम्बन्धानुपपत्तिः परीक्षणीया वर्तते तद् यदा परीक्ष्यते तदा ज्ञायते कश्चित् पदार्थः दृश्यते इत्यस्य कोऽर्थः इति विचार्यते यदि दृश्यते किं तत् स्वप्रकाशं वा तर्हि कथं दृश्यते प्रमाणेन दृश्यते अत एव स्वप्रकाशं न स्वप्रकाशं चेत् प्रमाणापेक्षा न भविष्यति परन्तु दृश्यते जडं तत् ज्ञानात्मकं नास्ति स्वप्रकाशं नास्ति तर्हि कथमिदं जगत् दृश्यते इति शङ्कायां प्रकाशपदार्थेन सम्बन्धं विना न दृश्यते कोऽसौ प्रकाशपदार्थः कश्चित् अस्ति वा इत्युक्ते अस्ति श्रुत्या आत्मैव स्वप्रकाशः आत्मा परप्रकाशः इत्युक्ते पुनः अनवस्था तस्मात् श्रुतिस्तु स्पष्टं वदति तस्य भाषा सर्वमिदं विभाति तस्मात् स्वप्रकाशः कश्चित् पदार्थः सर्वसम्बन्धी वर्तते तत्सम्बन्धात् इदं सर्वं दृश्यते तर्हि स्वप्रकाशस्य तस्य अनेन सह कः सम्बन्धः इति विचारणीयं विचार्यमाणे श्रुतिर्वदति न कोऽपि सम्बन्धः इति असङ्गो ह्ययं पुरुषः इत्यादिना तर्हि किं कर्तव्यम् एकया लक्षणया यदि मिथ्यात्वं सिद्ध्यति चेत् पञ्चमं कुतः इति लक्षणम् एकेन लक्षणेन यदि मिथ्यात्वं सिद्ध्यति पञ्चलक्षणानि किमर्थानि इति प्रश्नः क्रियते अस्य प्रश्नस्य किं समाधानम् उच्यते इत्युक्ते लक्षणस्य लक्षणान्तर अदूषकत्वात् इति नैयायिकाः लिखन्ति एकस्य पदार्थस्य अनेकानि लक्षणानि भवन्ति कः क्लेशः भवतु विरोधो नास्ति एकेन न सिद्ध्यति इति कृत्वा द्वितीयम् उच्यते इति न सहस्रनामानि सन्ति एकेन नाम्ना सिद्ध्यति खलु नामानि सन्ति एकेनैव नाम्ना भगवतः स्तुतिः सम्भवेत् भिन्नानि नामानि सन्ति तर्हि भिन्नभिन्ननाम्नाम् उच्चारणेन अस्माभिः किं क्रियते भिन्नं भिन्नम् अदृष्टं कल्प्यते तस्मात् एकैकं नामापि न व्यर्थम् एकस्य अनेकानि लक्षणानि सम्भवन्ति इत्येव सम्भवन् मात्रेण आचार्यैः लक्षणानि अनुदितानि अत्र तु किमर्थम् उच्यन्ते इत्युक्ते न्यायामृतकारैः खण्डितानि इति कृत्वा अनुद्यन्ते यत् खण्डनं तत् समीचीनं न इति प्रतिपादनाय उच्यते इदानीं कुत्र आगतम् आसीत् अस्माभिः दृग्दृश्यसम्बन्धः परीक्षणीयः तदानीम् अयं दृक्पदार्थस्सु असङ्गः इत्युच्यते गीतायां तर्हि कथं दृश्यत्वम् असङ्गस्य कथम् आत्मनः दृश्येन सम्बन्धः एव नास्ति इति प्रतीयते तर्हि किं कर्तव्यम् इत्युक्ते असङ्गत्वश्रुतिरपि योजनीया दृश्यत्वं च समर्थनीयं
तर्हि विद्यमानः यः सम्बन्धः सः आध्यासिकः इति कल्पनीयं भवति। एवञ्च आध्यासिकसम्बन्धेन यदि जगत् समग्रं ब्रह्मणा सह सम्बद्धं न स्यात् तर्हि न दृश्येत इत्येव। नैव दृश्येत, जडं चेत् नैव दृश्यते, द्रष्टुं तस्य अवकाशः एव नास्ति, परन्तु दृश्यते इति अस्माकम् अनुभवः समर्थनीयश्चेत् अवश्यम् आध्यासिकसम्बन्धेन सम्बद्धम् इति निर्णेतव्यं भवति। आध्यासिकसम्बद्धेन सम्बद्धम् इत्यस्य अपरः अर्थः तत्र परमार्थतो नास्ति इति, तस्मात् नास्ति इति लभ्यते। तदेव गीतायामपि उक्तं, मत्स्थानि सर्वभूतानि न चाहं तेषु अवस्थितः न च मत्स्थानि भूतानि पश्य मे योगम् ऐश्वरम्। इदमेव अस्य लक्षणस्यैव मूलभूतं स्मृतिवाक्यम्। मत्स्थानि सर्वभूतानि इत्यनेन प्रसक्तिरुक्ता न चाहं तेषु अवस्थितः इत्यनेन असङ्गत्वम् उक्तं। तर्हि किं कर्तव्यम्? आध्यासिकसम्बन्धेन वर्तते इति वक्तव्यं। तर्हि परमार्थः कः? न च मत्स्थानि भूतानि इत्येव अयमेव परमार्थः। इत्येवं गीतायाम् इदमेव मम ईश्वरत्वम् अविद्यमानं प्रदर्शयन् अस्मि, इदमेव मम ईश्वरत्वम् इति भगवान् साक्षात् कण्ठतः श्रावयति। तस्मात् तदनुसारेण ब्रह्मणि प्रपञ्चस्य अत्यन्ताभावप्रतियोगित्वरूपं मिथ्यात्वम् अत्र प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वम् इत्यनेन लक्षणेन प्रतिपाद्यते इत्येव। इदानीं विरामं कुर्मः। एवं क्रमेण किञ्चित् आरम्भे उक्त्वा एतत् सर्वं बुद्धौ वर्तते चेत् पङ्क्तियोजनं वेगेन कर्तुं शक्यते। आचार्येभ्यः धन्यवादाः।